सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। परिश्रमेण साध्यं सर्वं। कश्चन बालकः, तस्य पिता नितरां निर्धनः। बालकः अध्ययनं कर्तुम् इच्छति, किन्तु यस्मिन् गृहे उदरपूरणसमस्यायाः एव उत्तरं न स्यात्, तत्र तस्य अध्ययनाय व्यवस्था कथं भवेत्? अतः विद्यालयं गच्छतः स्वसमवयस्कान् बालान् दृष्ट्वा सः निश्वसिति। सः स्नेहपरः, मृदुभाषी, उत्साहमूर्तिः च। पित्रा सह कार्यं कुर्वन् एव सः बहूनां बालानां मैत्रीं सम्पादितवान्। ते बालाः तम् अक्षराणि अपाठयन्। अक्षराभ्यासं कृत्वा अन्यैः उपयुक्तपूर्वाणि पुस्तकानि पठन् सः शब्दज्ञानादिकं प्राप्तवान्। पुत्रः विद्यालयं प्रति प्रेषणीयः इति पितुः अपि तीव्रा इच्छा, किन्तु निर्धनताजन्या असहायकता तं बाधते। अधिकधनसम्पादनाशया सः कदाचित् पुत्रेण सह कलकत्तानगरं प्रति प्रस्थितवान्। रैल्यानेन गमनाय धनं न आसीत् इत्यतः तौ पादाभ्याम् एव प्रस्थितवन्तौ। मध्याह्नपर्यन्तं चलित्वा श्रान्तौ तौ कस्यचित् वृक्षस्य अधः उपविष्टवन्तौ। श्रान्तः पिता अवदत्, न जाने अवाभ्यां कियद्दूरम् आगतम् इति। तदा पुत्रः अवदत्, आवां 20 मैल् दूरम् अतिक्रान्तवन्तौ स्वः इति। तत् त्वया कथं ज्ञातम्? पिता आश्चर्येण अपृच्छत्। मार्गपार्श्वे शिलासु दूरं लिखितं भवति, तत् मया अवलोकितम् इति अवदत् पुत्रः। पुत्रस्य तीक्ष्णमतित्वं दृष्ट्वा पिता नितरां सन्तुष्टः। अयं कथमपि विद्यालयं प्रति प्रेषणीयः एव, तदर्थं ग्रामपरिसरः एव उचितः इति निश्चित्य सः नगरं प्रति गमनस्य चिन्तनं परित्यज्य ग्रामं प्रत्यगच्छत्। ग्रामे स्वयं परिश्रमं कुर्वन् उपवासादिकम् आचरन् पुत्रं विद्यालयं प्रति प्रेषितवान्। ग्रामविद्यालये अध्ययनं समाप्तम्। अग्रे कथम् इति पितुः चिन्ता। भवान् नगरे कस्मिंश्चित् विद्यालये मम प्रवेशं कारयतु। अहं भृतकादिकार्यं कुर्वन् मम व्ययार्थं धनं सम्पादयिष्यामि इति पितरम् अवदत् बालकः। एतदनुगुणं पिता पुत्रं नगरीयविद्यालयं प्रति प्रेषितवान्। तत्र अयं बालकः श्रद्धया पठन् सर्वेषाम् अध्यापकानां प्रियः जातः। सर्वेषां साहाय्येन विद्यार्थिवेतनादिप्राप्त्या च सः अध्ययनम् अनुवर्तितवान्। कलकत्ता संस्कृतविद्यालये पठन् सः व्याकरणे, साहित्ये, वेदान्ते च प्रावीण्यं प्राप्तवान्। अध्ययनोत्तरं सः महाविद्वान् इति ख्यातिं गतः। तस्य वैदुष्यं दृष्ट्वा कलकत्ता विद्वन्मण्डली तस्मै विद्यासागरः इति उपाधिं प्रादात्। सः फोर्ट विलियम महाविद्यालये प्राध्यापकत्वेन नियुक्तिं प्राप्नोत्। एवं परिश्रमेण विद्वत्तां प्राप्तवतः तस्य नाम ईश्वरचन्द्र विद्यासागरः इति।